श्रीशनैश्चरस्तोत्रम्। ॐ अस्य श्रीशनैश्चरस्तोत्रमहामन्त्रस्य कश्यप ऋषिः अनुष्टुप् शनैश्चरो देवता शं बीजं नं शक्तिः मम कीलकं शनैश्चरप्रसादसिद्ध्यर्थे जपे विनियोगः। चापासनोग्रधरथस्थु नीलः प्रत्यङ्मुखः काश्यपगोत्रजातः सशोलचापेषु गदाधरो व्यात् सौराष्ट्रदेशप्रभवश्च सौरिः। नीलाम्बरो नीलवपुः किरीटी गृध्रासनस्थो विकृताननश्च केयूरहारादिविभूषिताङ्गः सदास्तु मे मन्दगतिः प्रसन्नः। शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने नमः सर्वात्मने तुभ्यं नमो नीलाम्बराय च। द्वादशाष्टमजनमानि द्वितीयान्तेषु राशिषु ये ये मे सङ्गता दोषाः सर्वे नश्यन्तु वै प्रभो। सूत उवाच शृणुध्वं मुनयः सर्वे शनिपीडाहरं शुभं शनिप्रीतिकरं स्तोत्रं सर्वाभीष्टफलप्रदम्। पुरा कैलासशिखरे पार्वत्यै शङ्करेण च उपदिष्टं शनिस्तोत्रं प्रवक्ष्यामि तपोधनाः। रघुवंशेति विख्यातो राजा दशरथः प्रभुः बभूव चक्रवर्ती च सप्तद्वीपाधिपो बली। कृत्तिकान्ते शनौ याते दैवैर्यापिते हि सह रोहिणी शकटं भित्त्वा शनिर्यास्यति साम्प्रतम्। इत्थं शकटभेदेन सुरासुरभयङ्करम् द्वादशाब्दं तु दुर्भिक्षं भविष्यति सुदारुणम्। देशाश्च नगरग्रामाः भयभीताः समन्ततः ब्रुवन्ति सर्वलोकानां भयमेतत्समागमम्। एवमुक्तस्तवो वाक्यं मन्त्रभिः सह पार्थिवः व्याकुलं तु जगद्दृष्ट्वा पौरजानपदादिकम्। पप्रच्छ प्रयतो राजा वसिष्ठ प्रमुखान् ऋषीन् समाधानं किमस्यास्ति ब्रूत मे मुनिसत्तमाः। प्रजानां परिरक्ष्यायै सर्वज्ञः सर्वदर्शिनः तच्छ्रुत्वा मुनयः सर्वे प्रोचुरस्य बलं महत्। शनैश्चरेण शकटे तस्मिन् भिन्ने कुतः प्रजाः अयं योगो ह्यसाध्यं तु शक्रब्रह्मादिभिस्तथा। स तु सञ्चित्य मनसा सहसा पुरुषर्षभः समादाय धनुर्दिव्यं दिव्यायुधसमन्वितं रथमारुह्य वेगेन गतो नक्षत्रमण्डलं सपादयोजनं लक्ष्यं सूर्यस्योपरि संस्थितं। रोहिणीं पृष्ठतः स्थाप्य राजा दशरथस्तदा रथे तु काञ्चने दिव्ये सर्वरत्नविभूषिते हंसवर्ण हयैर्युक्ते महाकेतु समुच्चिते दीप्यमानो महारक्त किरीट कटकादिभिः बभ्राज स तदाकाशे द्वितीय इव भास्करः। आकर्णपूर्णचापेन संहारास्त्रं न्यजोयत संहारास्त्रं शनिर्दृष्ट्वा सुरासुरभयङ्करम्। कृत्तिकान्ते तदा स्थित्वा प्रविशन् किल रोहिणीं दृष्ट्वा दशरथं चाग्रेस्तस्थौ च भ्रुकुटीमुखः हसित्वा तद्भयात् सौरीरिदं वचनमब्रवीत्। पौरुषं तव राजेन्द्र सुरासुरभयङ्करं देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः मायावलोकिताः सर्वे दैन्यमाशु व्रजन्ति ते। तुष्टोऽहं तव राजेन्द्र तपसा पौरुषेण च वरं ब्रूहि प्रदास्यामि मनसा यदभीप्सितं। दशरथ उवाच प्रसादं कुरु मे सौरे वरदो यदि मे स्थितः अद्य प्रभृति मे राष्ट्रे पीडाकार्या न कस्यचित्। रोहिणीं भेदित्वा तु न गन्तव्यं त्वया शने सरितः सागराः सर्वे यावच्चन्द्रार्कमेदिनीं। द्वादशाब्दं तु दुर्भिक्षं कदाचिद् भविष्यति याचितं तो मया सौरे नान्यमिच्छाम्यहं वरम्। एवमस्त्विति सुप्रीतो वरं प्रादात्तु शाश्वतम् कीर्तिरेषा त्वदीया च त्रैलोक्ये सम्भविष्यति। प्राप्य चैनं वरं राजा कृतकृत्यो भवत्तदा एवं वरं तु साम्प्रप्य हृष्टरोमास पार्थिवः
रथोपस्थे धनुः स्थाप्य भूत्वा चैव कृताञ्जलिः ध्यात्वा सरस्वती देवीं गणनाथं विनायक राजा दशरथः स्तोत्रं सौरेरिदमथाकरोत् दशरथ उवाच नमः कृष्णाय नीलाय शिखिकण्ठनिभाय च नमो नीलमुखाब्जाय नीलोत्पलनिभाय च नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदरभयानक नमः पुरुषनेत्राय स्थूलरोणे नमो नमः नमो नित्यं शुद्धार्ताय अतृप्ताय नमो नमः नमो दीर्घाय शुष्काय कालदृष्ट्राय नेति नमः नमस्ते घोररूपाय दुर्निरीक्ष्याय ते नमः नमो घोराय रौद्राय भीषणाय करालिने नमस्ते सर्वभक्ष्याय वलीमुख नमोऽस्तु ते सूर्यपुत्र नमस्तेस्तु भास्करो भयदायिने अधोदृष्टे नमस्तेस्तु संवर्तक नमो नमः नमो मन्दगते तुभ्यं निस्त्रिंशाय नमो नमः नमो दुःशददेहाय नित्ययोगरताय च ज्ञानदृष्टे नमस्तेस्तु कश्यपात्मजसूनवे तुष्टो ददासि त्वं राज्यं क्रुद्धो हरसि तत्क्षणात् देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः त्वयावलोकिताः सर्वे दैन्यमाशुव्रजन्ति ते ब्रह्मा शक्रो यमश्चैव ऋषयः सप्तसागराः राज्यभ्रष्टा भवन्तीह तव दृष्ट्यावलोकिताः देशाश्च नगरग्रामाः द्वीपाश्च गिरयस्तथा सरितः सागराः सर्वे नाशं यान्ति समूलतः प्रसादं कुरु मे सौरे वरदोऽसि महाबल एवमुक्तस्तदा सौरिः ग्रहराजो महाबलः अब्रवीच्च शनिर्वाक्यं हृष्टरोमास भास्करिः शनिरुवाच तुष्टोऽहं तव राजेन्द्र स्तोत्रेणानेन सुब्रत वरं ब्रूहि प्रदास्यामि मनसा यदभीप्सितं दशरथ उवाच प्रसन्नो यदि मे सौरे पीडां कुरु न कस्यचित् देवासुरमनुष्याणां पशुपन्नगपक्षिणां शनिरुवाच ग्रहणाश्च ग्रहाज्ञेयाः ग्रहाः पीडकारः स्मृताः अदेयोऽपि वरोऽस्माभिः तुष्टोऽहं तु ददामि मे देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः पशुपक्षी मृगा वृक्षाः पीडामुञ्चन्तु सर्वदा त्वया प्रोक्तमिदं स्तोत्रं यः पठेदिह मानवः एककालं क्वचित् कालं पीडामुञ्चामि तस्य वै मृत्युस्थानगतो वापि जन्मव्ययगतोऽपि वा पठते श्रद्धया युक्ता शुचि स्नात्वा समाहितः शमीपत्रैः समभ्यर्च प्रतिमां लोहजां मम मशोदनं तिलैर्मिश्रं दद्याल्लोहं तु दक्षिणां कृष्णाङ्गां महसीं वस्त्रं मामुद्दिश्य द्विजातये मद्दिने तु विशेषेण स्तोत्रेणानेन पूजयेत् पूजयित्वा जपेत स्तोत्रं भुक्त्वा चैव कृताञ्जलिः तस्य पीडां न चैवाहं करिष्यामि कदाचन गोचरे जन्मलग्ने वा दशास्वन्तर्दशासु च रक्ष्यामि सततं तस्य पीडास्वन्यग्रहस्य च अनेनैव प्रकारेण पीडामुक्तं जगद् भवेत् सूत उवाच वरद्वयं तु सम्प्राप्य राजा दशरथस्तदा मेने कृतार्थमात्मानं नमस्कृत्य शनैश्चरं शनिना चाभ्यनुज्ञातः स्वस्थानमगतं तपः स्वस्थानं च ततो गत्वा प्राप्तकामो भवत्तदा कोणः शनैश्चरो मन्दः छाया हृदयनन्दनः मार्ताण्डजस्तथा शौरिः पातङ्गिरिग्रहनायकः ब्रह्मण्यः क्रूरकर्मा च नीलवस्त्रोञ्जनद्युतिः द्वादशैतानि नामानि यः पठेच्च दिने दिने विषमस्थोऽपि भगवान् सुप्रीतस्तस्य जायते मन्दवारे शुचिः स्नात्वा मीताहारो जितेन्द्रियः तद्वर्णकुसुमैर्युक्तं सर्वाङ्गं द्विजसत्तमाः पूरयित्वान्नपानाद्यैः स्तोत्रं यः प्रियतः पठेत् पुत्रकामो लभेत् पुत्रं धनकामो लभेत् धनं राज्यकामो लभेद्राज्यं जयार्थी विजयी भवेत् आयुष्कामो लभेदायुः श्रीकामः श्रियमाप्नुयात् यद्यदिच्छति तत्सर्वं भगवान् भक्तवत्सलः चिन्तितानि च सर्वाणि ददाति च न संशयः श्रीनवग्रह पीडाहरस्तोत्रम् सिन्दूरारुणरक्ताङ्गः कर्णान्तागतलोचनः सहस्रकिरणः श्रीमान् सप्ताश्वकृतवाहनः
गभस्तिमाली भगवान् शिवपूजापरायणः करोतु मे महाशान्तिं ग्रहपीडां व्यपोहतु जगदाप्यायनकरो ह्यमृताधारशीतलः सोमः सौम्येन भावेन ग्रहपीडां व्यपोहतु पद्मरागनिभानेन देहेना पिङ्गललोचनः अंगारकः शिवे भक्तो रुद्रार्चनपरायणः रुद्रसद्भावसम्पन्नो रुद्रध्यानेकमनसः ग्रहपीडाभयं सर्वं विनाशयतु मे सदा कुङ्कुमच्छविदेहेन चारुद्युतकरतः सदा शिवभक्तो बुधः श्रीमान् ग्रहपीडां व्यपोहतु धातु चामीकरच्छायः सर्वज्ञानकृतालयः बृहस्पतिः सदा कालमीशानार्चन तत्परः सोऽपि मे शान्तचित्तेन परमेण समाहितः ग्रहपीडां विनिर्जित्य करोतु विजयं सदा हिमकुन्देन्दुतुल्याभः सुरदैत्येन्द्रपूजितः शुक्रः शिवार्चनरतो ग्रहपीडां व्यपोहतो भिन्नाञ्जनचयच्छायः सरक्तनयनद्युतिः शनैश्चरः शिवे भक्तो ग्रहपीडां व्यपोहतो नीलाञ्जननिभः श्रीमान् सैहिकेयो महाबलः शिवपूजापरो राहुः ग्रहपीडा व्यपोहतो धूम्राकारो ग्रहः केतुरेशान्यां दिशि संस्थितः वर्तुलोतीव विस्तीर्णलोचनश्चैव विभीषणः पलाशधूम्रसङ्काशो ग्रहपीडापकारकः घोरदंष्ट्राकरालश्च करोतु विजयं मम खड्गखेटकहस्तश्च वरेण्यो वरदः शुभः शिवभक्तश्चाग्रमजनमा ग्रहपीडां व्यपोहतु एते ग्रहा महात्मानो महेशार्चनभाविताः शान्तिं कुर्वन्तु मे हृष्टाः सदा कालं हितैषिणः श्रीशनिरक्षास्तोत्रम् ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तमुत्तमम् ॐ अस्य श्रीशनिस्तवराजस्य सिन्धुद्वीपऋषिः गायत्री छन्दः श्रीशनैश्चरदेवता श्रीशनैश्चरप्रीत्यर्थे पाठे विनियोगः शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखिकण्ठनिभःश्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतोरभिनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठे नित्यं सौरेर्नामार्बलैर्युतम् सुखे पुत्री चिरायुश्च स भवेन्नात्र संशयः ॐ अस्य श्रीशनैश्चरस्तोत्रमहामन्त्रस्य कश्यपऋषिः अनुष्टुप्छन्दः शनैश्चरो देवता शं बीजं नं शक्तिः मं कीलकं शनैश्चरप्रसादसिद्ध्यर्थे जपे विनियोगः चापासनोग्रधरथस्थुनीलः प्रत्यङ्गमुखः काश्यपगोत्रजातः सशोलचापेषु गदाधरो व्यात् सौराष्ट्रदेशप्रभवश्च सौरिः नीलाम्बरो नीलवपुः किरीटी गृध्रासनस्थो विकृताननश्च केयूरहारादिविभूषिताङ्गः सदास्तु मे मन्दगतिः प्रसन्नः शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने नमः सर्वात्मने तुभ्यं नमो नीलाम्बराय च द्वादशाष्टमजनमानि द्वितीयान्तेषु राशिषु ये ये मे सङ्गता दोषाः सर्वे नश्यन्तु वै प्रभो सूत उवाच शृणुध्वं मुनयः सर्वे शनिपीडाहरं शुभम् शनिप्रीतिकरं स्तोत्रं सर्वाभीष्टफलप्रदम् पुरा कैलासशिखरे पार्वत्यै शङ्करेण च उपदिष्टं शनिस्तोत्रं प्रवक्ष्यामि तपोधनाः रघुवंशेति विख्यातो राजा दशरथः प्रभुः बभूव चक्रवर्ती च सप्तद्वीपाधिपो बली कृत्तिकान्ते शनौ याते दैवैर्यापिते हि सह रोहिणी शकटं भित्त्वा शनिर्यास्यति साम्प्रतम् इत्थं शकटभेदेन सुरासुरभयङ्करम्
द्वादशाब्दं तु दुर्भिक्षं भविष्यति सुदारुणं देशाश्च नगरग्रामाः भयभीताः समन्ततः ब्रुवन्ति सर्वलोकानां भयमेतत्समागमम् एवमुक्तस्तवो वाक्यं मन्त्रभिः सह पार्थिवः व्याकुलं तु जगद्दृष्ट्वा पौरजानपदादिकं पप्रच्छ प्रयतो राजा वसिष्ठ प्रमुखान् ऋषीन् समाधानं किमस्यास्ति ब्रूत मे मुनिसत्तमाः प्रजानां परिरक्ष्यायै सर्वज्ञः सर्वदर्शिनः तच्छ्रुत्वा मुनयः सर्वे प्रोचुरस्य बलं महत् शनैश्चरेण शकटे तस्मिन् भिन्ने कुतः प्रजाः अयं योगो ह्यसाध्यं तु शक्रब्रह्मादिभिस्तथा स तु सञ्चित्य मनसा सहसा पुरुषर्षभः समादाय धनुर्दिव्यं दिव्यायुधसमन्वितं रथमारुह्य वेगेन गतो नक्षत्रमण्डलं सपादयोजनमलक्ष्यं सूर्यस्योपरि संस्थितं रोहिणीं पृष्ठतः स्थाप्य राजा दशरथस्तदा रथे तु काञ्चने दिव्ये सर्वरत्नविभूषिते हंसवर्णहयैर्युक्ते महाकेतु समुच्चिते दीप्यमानो महारक्तकिरीटकटकादिभिः बभ्राज स तदाकाशे द्वितीय इव भास्करः आकर्णपूर्णचापेन संहारास्त्रं न्यजोयत संहारास्त्रं शनिर्दृष्ट्वा सुरासुरभयङ्करम् कृत्तिकान्ते तदा स्थित्वा प्रविशन् किल रोहिणीं दृष्ट्वा दशरथं चाग्रे तस्थौ च भ्रुकुटीमुखः हसित्वा तद्भयात् सौरीरिदं वचनमब्रवीत् पौरुषं तव राजेन्द्र सुरासुरभयङ्करं देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः मायावलोकिताः सर्वे दैन्यमाशु व्रजन्ति ते तुष्टोऽहं तव राजेन्द्र तपसा पौरुषेण च वरं ब्रूहि प्रदास्यामि मनसा यदभीप्सितं दशरथ उवाच प्रसादं कुरु मे सौरे वरदो यदि मे स्थितः अद्य प्रभृति मे राष्ट्रे पीडा कार्या न कस्यचित् रोहिणीं भेदित्वा तु न गन्तव्यं त्वया शने सरितः सागराः सर्वे यावच्चन्द्रार्कमेदिनीं द्वादशाब्दं तु दुर्भिक्षं कदाचिद् भविष्यति याचितं तो मया सौरे नान्यमिच्छाम्यहं वरम् एवमस्त्विति सुप्रीतो वरं प्रादात्तु शाश्वतं कीर्तिरेषा त्वदीया च त्रैलोक्ये सम्भविष्यति प्राप्य चैनं वरं राजा कृतकृत्यो भवत्तदा एवं वरं तु साम्प्रप्य हृष्टरोमास पार्थिवः रथोपस्थे धनुः स्थाप्य भूत्वा चैव कृताञ्जलिः ध्यात्वा सरस्वती देवीं गणनाथं विनायकं राजा दशरथः स्तोत्रं सौरेरिदमथाकरोत् दशरथ उवाच नमः कृष्णाय नीलाय शिखिकण्ठनिभाय च नमो नीलमुखाब्जाय नीलोत्पलनिभाय च नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदरभयानक नमः पुरुषनेत्राय स्थूलरोणे नमो नमः नमो नित्यं शुद्धार्ताय अतृप्ताय नमो नमः नमो दीर्घाय शुष्काय कालदृष्ट्राय नेति नमः नमस्ते घोररूपाय दुर्निरीक्ष्याय ते नमः नमो घोराय रौद्राय भीषणाय करालिने नमस्ते सर्वभक्ष्याय वलीमुख नमोऽस्तु ते सूर्यपुत्र नमस्तेस्तु भास्करो भयदायिने अधो दृष्टे नमस्तेस्तु संवर्तक नमो नमः नमो मन्दगते तुभ्यं निस्त्रिंशाय नमो नमः नमो दुःशददेहाय नित्ययोगरताय च ज्ञानदृष्टे नमस्तेस्तु कश्यपात्मजसूनवे तुष्टो ददासि त्वं राज्यं क्रुद्धो हरसि तत्क्षणात् देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः त्वयावलोकिताः सर्वे दैन्यमाशु व्रजन्ति ते ब्रह्मा शक्रो यमश्चैव ऋषयः सप्तसागराः राज्यभ्रष्टा भवन्तिह तव दृष्ट्यावलोकिताः देशाश्च नगरग्रामाः द्वीपाश्च गिरयस्तथा सरितः सागराः सर्वे नाशं यान्ति समूलतः प्रसादं कुरु मे सौरे वरदोऽसि महाबल एवमुक्तस्तदा सौरिः ग्रहराजो महाबलः अब्रवीच्च शनिर्वाक्यं हृष्टरोमास भास्करिः शनिरुवाच
तुष्टोऽहं तव राजेन्द्र स्तोत्रेणानेन सुब्रत वरं ब्रूहि प्रदास्यामि मनसा यदभीप्सितं। दशरथ उवाच प्रसन्नो यदि मे सौरे पीडां कुरु न कस्यचित् देवासुरमनुष्याणां पशुपन्नगपक्षिणां। शनिरुवाच ग्रहणाश्च ग्रहाज्ञेयाः ग्रहाः पीडकारः स्मृताः अदेयोऽपि वरोऽस्माभिः तुष्टोऽहं तु ददामि मे। देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः पशुपक्षी मृगा वृक्षाः पीडामुञ्चन्तु सर्वदा। त्वया प्रोक्तमिदं स्तोत्रं यः पठेदिह मानवः एककालं क्वचित् कालं पीडामुञ्चामि तस्य वै। मृत्युस्थानगतो वापि जन्मव्ययगतोऽपि वा पठते श्रद्धया युक्तः शुचि स्नात्वा समाहितः। शमीपत्रैः समभ्यर्च प्रतिमां लोहजां मम मशोदनं तिलैर्मिश्रं दद्याल्लोहं तु दक्षिणां। कृष्णाङ्गां महसीं वस्त्रं मामुद्दिश्य द्विजातये मद्दिने तु विशेषेण स्तोत्रेणानेन पूजयेत्। पूजयित्वा जपेत स्तोत्रं भुक्त्वा चैव कृताञ्जलिः तस्य पीडां न चैवाहं करिष्यामि कदाचन। गोचरे जन्मलग्ने वा दशास्वन्तर्दशासु च रक्ष्यामि सततं तस्य पीडास्वन्यग्रहस्य च। अनेनैव प्रकारेण पीडामुक्तं जगद् भवेत्। सूत उवाच वरद्वयं तु सम्प्राप्य राजा दशरथस्तदा मेने कृतार्थमात्मानं नमस्कृत्य शनैश्चरं शनिना चाभ्यनुज्ञातः स्वस्थानमगतं तपः। स्वस्थानं च ततो गत्वा प्राप्तकामो भवत्तदा। कोणः शनैश्चरो मन्दः छाया हृदयनन्दनः मार्ताण्डजस्तथा शौरिः पातङ्गिरिग्रहनायकः ब्रह्मण्यः क्रूरकर्मा च नीलवस्त्रोञ्जनद्युतिः। 12 नामानि यः पठेच्च दिने दिने विषमस्थोऽपि भगवान् सुप्रीतस्तस्य जायते। मन्दवारे शुचिः स्नात्वा मीताहारो जितेन्द्रियः तद्वर्णकुसुमैर्युक्तं सर्वाङ्गं द्विजसत्तमाः। पूरयित्वान्नपानाद्यैः स्तोत्रं यः प्रयतः पठेत् पुत्रकामो लभेत् पुत्रं धनकामो लभेत् धनं राज्यकामो लभेत् राज्यं जयार्थी विजयी भवेत्। आयुष्कामो लभेदायुः श्रीकामः श्रियमाप्नुयात्। यद्यदिच्छति तत्सर्वं भगवान् भक्तवत्सलः चिन्तितानि च सर्वाणि ददाति च न संशयः। श्रीनवग्रह पीडाहरस्तोत्रम् सिन्दूरारुणरक्ताङ्गः कर्णान्तागतलोचनः सहस्रकिरणः श्रीमान् सप्ताश्वकृतवाहनः गभस्तिमाली भगवान् शिवपूजापरायणः। करोतु मे महाशान्तिं ग्रहपीडां व्यपोहतु जगदाप्यायनकरो यम्रताधारशीतलः सोमः सौम्येन भावेन ग्रहपीडां व्यपोहतु पद्मरागनिभानेन देहेना पिङ्गललोचनः। अङ्गारकः शिवे भक्तो रुद्रार्चनपरायणः रुद्रसद्भावसम्पन्नो रुद्रध्यानेकमनसः ग्रहपीडाभयं सर्वं विनाशयतु मे सदा। कुङ्कुमच्छविदेहेन चारुद्युतकरतः सदा शिवभक्तो बुधः श्रीमान् ग्रहपीडां व्यपोहतु। धातु चामीकरच्छायः सर्वज्ञानकृतालयः बृहस्पतिः सदा कालमीशानार्चन तत्परः सोऽपि मे शान्तचित्तेन परमेण समाहितः। ग्रहपीडां विनिर्जित्य करोतु विजयं सदा। हिमकुन्देन्दुतुल्याभः सुरदैत्येन्द्रपूजितः शुक्रः शिवार्चनरतो ग्रहपीडां व्यपोहतु। भिन्नाञ्जनचयच्छायः सरक्तनयनद्युतिः शनैश्चरः शिवे भक्तो ग्रहपीडां व्यपोहतु। नीलाञ्जननिभः श्रीमान् सैहिकेयो महाबलः शिवपूजापरो राहुग्रहपीडा व्यपोहतु। धूम्राकारो ग्रहः केतुरेशान्यां दिशि संस्थितः वर्तुलोतीव विस्तीर्णलोचनश्चैव विभीषणः। पलाशधूम्रसङ्काशो ग्रहपीडापकारकः घोरदंष्ट्राकरालश्च करोतु विजयं मम। खड्गखेटकहस्तश्च वरेण्यो वरदः शुभः शिवभक्तश्चाग्रमजन्माग्रहपीडां व्यपोहतु। एते ग्रहा महात्मानो महेशार्चन भाविताः
शान्तिं कुर्वन्तु मे हृष्टाः सदा कालं हितैषिणः। श्रीशनिरक्षास्तोत्रम् ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तौमुत्तमम्। ॐ अस्य श्रीशनिस्तवराजस्य सिन्धुद्वीपऋषिः गायत्री छन्दः श्रीशनैश्चर देवता श्रीशनैश्चर प्रीत्यर्थे पाठे विनियोगः। शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखिकण्ठनिभश्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु गृहराजः कटिं पातु सर्वतोरभिनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठे नित्यं सौरेर्नामार्बलैर्युतम् सुखे पुत्री चिरायुश्च स भवेन्नात्र संशयः। ॐ अस्य श्रीशनैश्चर स्तोत्र महामन्त्रस्य कश्यप ऋषिः अनुष्टुभ छन्दः शनैश्चरो देवता शं बीजं नं शक्तिः मम कीलकं शनैश्चर प्रसाद सिद्ध्यर्थे जपे विनियोगः। चापासनो गृधरथस्थु नीलः प्रत्यङ्गमुखः काश्यपगोत्रजातः सशोलचापेषु गदाधरो व्यात् सौराष्ट्रदेशप्रभवश्च सौरिः नीलाम्बरो नीलवपुः किरीटी गृध्रासनस्थो विकृताननश्च केयूरहारादिविभूषिताङ्गः सदास्तु मे मन्दगतिः प्रसन्नः। शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने नमः सर्वात्मने तुभ्यं नमो नीलाम्बराय च। द्वादशाष्टमजनमानि द्वितीयान्तेषु राशिषु ये ये मे सङ्गता दोषाः सर्वे नश्यन्तु वै प्रभो। सूत उवाच शृणुध्वं मुनयः सर्वे शनिपीडाहरं शुभं शनिप्रीतिकरं स्तोत्रं सर्वाभीष्टफलप्रदम् पुरा कैलासशिखरे पार्वत्यै शङ्करेण च उपदिष्टं शनिस्तोत्रं प्रवक्ष्यामि तपोधनाः। रघुवंशेति विख्यातो राजा दशरथः प्रभुः बभूव चक्रवर्ती च सप्तद्वीपाधिपो बली कृत्तिकान्ते शनौ याते दैवैर्यापिते हि सह रोहिणी शकटं भित्त्वा शनिर्यास्यति साम्प्रतम् इत्थं शकटभेदेन सुरासुरभयङ्करम् द्वादशाब्दं तु दुर्भिक्षं भविष्यति सुदारुणम् देशाश्च नगरग्रामाः भयभीताः समन्ततः ब्रुवन्ति सर्वलोकानां भयमेतत्समागमम् एवमुक्तस्तवो वाक्यं मन्त्रभिः सह पार्थिवः व्याकुलं तु जगद्दृष्ट्वा पौरजानपदादिकम् पप्रच्छ प्रयतो राजा वसिष्ठ प्रमुखान् ऋषीन् समाधानं किमस्यास्ति ब्रूत मे मुनिसत्तमाः प्रजानां परिरक्ष्यायै सर्वज्ञः सर्वदर्शिनः तच्छ्रुत्वा मुनयः सर्वे प्रोचुरस्य बलं महत् शनैश्चरेण शकटे तस्मिन् भिन्ने कुतः प्रजाः अयं योगो ह्यसाध्यं तु शक्रब्रह्मादिभिस्तथा स तु सञ्चित्य मनसा सहसा पुरुषर्षभः समादाय धनुर्दिव्यं दिव्यायुधसमन्वितं रथमारुह्य वेगेन गतो नक्षत्रमण्डलं सपादयोजनं लक्ष्यं सूर्यस्योपरि संस्थितं रोहिणीं पृष्ठतः स्थाप्य राजा दशरथस्तदा रथे तु काञ्चने दिव्ये सर्वरत्नविभूषिते हंसवर्णहयैर्युक्ते महाकेतु समुच्चिते दीप्यमानो महारक्तकिरीटकटकादिभिः बभ्राज स तदाकाशे द्वितीय इव भास्करः आकर्णपूर्णचापेन संहारास्त्रं न्यजोयत संहारास्त्रं शनिर्दृष्ट्वा सुरासुरभयङ्करम् कृत्तिकान्ते तदा स्थित्वा प्रविशन् किल रोहिणीं दृष्ट्वा दशरथं चाग्रेस्तस्थौ च भ्रुकुटीमुखः हसित्वा तद्भयात् सौरीरिदं वचनमब्रवीत्
पौरुषं तव राजेन्द्र सुरासुरभयङ्करम् देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः मायावलोकिताः सर्वे दैन्यमाशु व्रजन्ति ते तुष्टोऽहं तव राजेन्द्र तपसा पौरुषेण च वरं ब्रूहि प्रदास्यामि मनसा यदभीप्सितं दशरथ उवाच प्रसादं कुरु मे सौरे वरदो यदि मे स्थितः अद्य प्रभृति मे राष्ट्रे पीडा कार्या न कस्यचित् रोहिणीं भेदित्वा तु न गन्तव्यं त्वया शने सरितः सागराः सर्वे यावच्चन्द्रार्कमेदिनीं द्वादशाब्दं तु दुर्भिक्षं कदाचिद् भविष्यति याचितं तो मया सौरे नान्यमिच्छाम्यहं वरम् एवमस्त्विति सुप्रीतो वरं प्रादात्तु शाश्वतम् कीर्तिरेषा त्वदीया च त्रैलोक्ये सम्भविष्यति प्राप्य चैनं वरं राजा कृतकृत्यो भवत्तदा एवं वरं तु साम्प्रप्य हृष्टरोमास पार्थिवः रथोपस्थे धनुः स्थाप्य भूत्वा चैव कृताञ्जलिः ध्यात्वा सरस्वती देवीं गणनाथं विनायकम् राजा दशरथः स्तोत्रं सौरेरिदमथाकरोत् दशरथ उवाच नमः कृष्णाय नीलाय शिखिकण्ठनिभाय च नमो नीलमुखाब्जाय नीलोत्पलनिभाय च नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदरभयानक नमः पुरुषनेत्राय स्थूलरोणे नमो नमः नमो नित्यं शुद्धार्ताय अतृप्ताय नमो नमः नमो दीर्घाय शुष्काय कालदृष्ट्राय नेति नमः नमस्ते घोररूपाय दुर्निरीक्ष्याय ते नमः नमो घोराय रौद्राय भीषणाय करालिने नमस्ते सर्वभक्ष्याय वलीमुख नमोऽस्तु ते सूर्यपुत्र नमस्तेस्तु भास्करो भयदायिने अधोदृष्टे नमस्तेस्तु संवर्तक नमो नमः नमो मन्दगते तुभ्यं निस्त्रिंशाय नमो नमः नमो दुःशददेहाय नित्ययोगरताय च ज्ञानदृष्टे नमस्तेस्तु कश्यपात्मजसूनवे तुष्टो ददासि त्वं राज्यं क्रुद्धो हरसि तत्क्षणात् देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः त्वयावलोकिताः सर्वे दैन्यमाशु व्रजन्ति ते ब्रह्मा शक्रो यमश्चैव ऋषयः सप्तसागराः राज्यभ्रष्टा भवन्तीह तव दृष्ट्यावलोकिताः देशाश्च नगरग्रामाः द्वीपाश्च गिरयस्तथा सरितः सागराः सर्वे नाशं यान्ति समूलतः प्रसादं कुरु मे सौरे वरदोऽसि महाबल एवमुक्तस्तदा सौरिः गृहराजो महाबलः अब्रवीच्च शनिर्वाक्यं हृष्टरोमास भास्करिः शनिरुवाच तुष्टोऽहं तव राजेन्द्र स्तोत्रेणानेन सुब्रत वरं ब्रूहि प्रदास्यामि मनसा यदभीप्सितं दशरथ उवाच प्रसन्नो यदि मे सौरे पीडां कुरु न कस्यचित् देवासुरमनुष्याणां पशुपन्नगपक्षिणां शनिरुवाच ग्रहणाश्च ग्रहाज्ञेयाः ग्रहाः पीडकारः स्मृताः अदेयोऽपि वरोऽस्माभिः तुष्टोऽहं तु ददामि मे देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः पशुपक्षी मृगा वृक्षाः पीडामुञ्चन्तु सर्वदा त्वया प्रोक्तमिदं स्तोत्रं यः पठेदिह मानवः एककालं क्वचित् कालं पीडामुञ्चामि तस्य वै मृत्युस्थानगतो वापि जन्मव्ययगतोऽपि वा पठते श्रद्धया युक्ता शुचि स्नात्वा समाहितः शमीपत्रैः समभ्यर्च प्रतिमां लोहजां मम मशोदनं तिलैर्मिश्रं दद्याल्लोहं तु दक्षिणां कृष्णाङ्गां महसीं वस्त्रं मामुद्दिश्य द्विजातये मद्दिने तु विशेषेण स्तोत्रेणानेन पूजयेत् पूजयित्वा जपेत स्तोत्रं भुक्त्वा चैव कृताञ्जलिः तस्य पीडां न चैवाहं करिष्यामि कदाचन गोचरे जन्मलग्ने वा दशास्वन्तर्दशासु च रक्ष्यामि सततं तस्य पीडास्वन्यग्रहस्य च अनेनैव प्रकारेण पीडामुक्तं जगद् भवेत् सूत उवाच वरद्वयं तु सम्प्राप्य राजा दशरथस्तदा मेने कृतार्थमात्मानं नमस्कृत्य शनैश्चरं शनिना चाभ्यनुज्ञातः स्वस्थानमगतं तपः स्वस्थानं च ततो गत्वा प्राप्तकामो भवत्तदा कोणः शनैश्चरो मन्दः छाया हृदयनन्दनः
मार्ताण्डजस्तथा शौरिः पातङ्गिर्ग्रहनायकः ब्रह्मण्यः क्रूरकर्मा च नीलवस्त्रोऽञ्जनद्युतिः द्वादशैतानि नामानि यः पठेच्च दिने दिने विषमस्थोऽपि भगवान् सुप्रीतस्तस्य जायते मन्दवारेषु च स्नात्वा मीताहारो जितेन्द्रियः तद्वर्णकुसुमैर्युक्तं सर्वाङ्गं द्विजसत्तमाः पूरयित्वान्नपानाद्यैः स्तोत्रं यः प्रियतः पठेत् पुत्रकामो लभेत् पुत्रं धनकामो लभेत् धनं राज्यकामो लभेद्राज्यं जयार्थी विजयी भवेत् आयुष्कामो लभेदायुः श्रीकामः श्रियमाप्नुयात् यद्यदिच्छति तत्सर्वं भगवान् भक्तवत्सलः चिन्तितानि च सर्वाणि ददाति च न संशयः श्रीनवग्रह पीडाहरस्तोत्रम् सिन्दूरारुणरक्ताङ्गः कर्णान्तागतलोचनः सहस्रकिरणः श्रीमान् सप्ताश्वकृतवाहनः गभस्तिमाली भगवान् शिवपूजापरायणः करोतु मे महाशान्तिं ग्रहपीडां व्यपोहतु जगदाप्यायनकरो यम्रताधारशीतलः सोमः सौम्येन भावेन ग्रहपीडां व्यपोहतु पद्मरागनिभानेन देहेना पिङ्गललोचनः अङ्गारकः शिवे भक्तो रुद्रार्चनपरायणः रुद्रसद्भावसम्पन्नो रुद्रध्यानेकमनसः ग्रहपीडाभयं सर्वं विनाशयतु मे सदा कुङ्कुमच्छविदेहेन चारुद्युतकरतः सदा शिवभक्तो बुधः श्रीमान् ग्रहपीडां व्यपोहतु धातु चामीकरच्छायः सर्वज्ञानकृतालयः बृहस्पतिः सदा कालमीशानार्चन तत्परः सोऽपि मे शान्तचित्तेन परमेण समाहितः ग्रहपीडां विनिर्जित्य करोतु विजयं सदा हिमकुन्देन्दुतुल्याभः सुरदैत्येन्द्रपूजितः शुक्रः शिवार्चनरतो ग्रहपीडां व्यपोहतु भिन्नाञ्जनचयच्छायः सरक्तनयनद्युतिः शनैश्चरः शिवे भक्तो ग्रहपीडां व्यपोहतु नीलाञ्जननिभः श्रीमान् सैहिकेयो महाबलः शिवपूजापरो राहुग्रहपीडा व्यपोहतु धूम्राकारो ग्रहः केतुरेशान्यां दिशि संस्थितः वर्तुलोतीव विस्तीर्णलोचनश्चैव विभीषणः पलाशधूम्रसङ्काशो ग्रहपीडापकारकः घोरदंष्ट्राकरालश्च करोतु विजयं मम खड्गखेटकहस्तश्च वरेण्यो वरदः शुभः शिवभक्तश्चाग्रमजन्माग्रहपीडां व्यपोहतु एते ग्रहा महात्मानो महेशार्चनभाविताः शान्तिं कुर्वन्तु मे हृष्टाः सदा कालं हितैषिणः श्रीशनिरक्षास्तोत्रम् ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तमुत्तमम् ॐ अस्य श्रीशनिस्तवराजस्य सिन्धुद्वीपऋषिः गायत्री छन्दः श्रीशनैश्चरदेवता श्रीशनैश्चरप्रीत्यर्थे पाठे विनियोगः शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखिकण्ठनिभश्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठे नित्यं सौरेर्नामार्बलैर्युतम् सुखे पुत्री चिरायुश्च स भवेन्नात्र संशयः ॐ अस्य श्रीशनैश्चरस्तोत्रमहामन्त्रस्य कश्यपऋषिः अनुष्टुप्छन्दः शनैश्चरो देवता शं बीजं नं शक्तिः मम कीलकं शनैश्चरप्रसादसिद्ध्यर्थे जपे विनियोगः चापासनोग्रधरथस्थु नीलः प्रत्यङ्गमुखः काश्यपगोत्रजातः सशोलचापेषु गदाधरो व्यात् सौराष्ट्रदेशप्रभवश्च सौरिः नीलाम्बरो नीलवपुः किरीटी गृध्रासनस्थो विकृताननश्च केयोरहारादिविभूषिताङ्गः
सदास्तु मे मन्दगतिः प्रसन्नः शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने नमः सर्वात्मने तुभ्यं नमो नीलाम्बराय च द्वादशाष्टमजनमानि द्वितीयान्तेषु राशिषु ये ये मे सङ्गता दोषाः सर्वे नश्यन्तु वै प्रभो। सूत उवाच शृणुध्वं मुनयः सर्वे शनिपीडाहरं शुभं शनिप्रीतिकरं स्तोत्रं सर्वाभीष्टफलप्रदं पुरा कैलासशिखरे पार्वत्यै शङ्करेण च उपदिष्टं शनिस्तोत्रं प्रवक्ष्यामि तपोधनाः। रघुवंशेति विख्यातो राजा दशरथः प्रभुः बभूव चक्रवर्ती च सप्तद्वीपाधिपो बली कृत्तिकान्ते शनौ याते दैवैर्यापितैः सह रोहिणी शकटं भित्त्वा शनिर्यास्यति साम्प्रतम् इत्थं शकटभेदेन सुरासुरभयङ्करं द्वादशाब्दं तु दुर्भिक्षं भविष्यति सुदारुणम् देशाश्च नगरग्रामाः भयभीताः समन्ततः ब्रुवन्ति सर्वलोकानां भयमेतत्समागमम् एवमुक्तस्तवो वाक्यं मन्त्रभिः सह पार्थिवः व्याकुलं तु जगद्दृष्ट्वा पौरजानपदादिकं पप्रच्छ प्रयतो राजा वसिष्ठः प्रमुखान् ऋषीन् समाधानं किमस्यास्ति ब्रूत मे मुनिसत्तमाः प्रजानां परिरक्ष्यायै सर्वज्ञः सर्वदर्शिनः तच्छ्रुत्वा मुनयः सर्वे प्रोचुरस्य बलं महत् शनैश्चरेण शकटे तस्मिन् भिन्ने कुतः प्रजाः अयं योगो ह्यसाध्यं तु शक्रब्रह्मादिभिस्तथा स तु सञ्चित्य मनसा सहसा पुरुषर्षभः समादाय धनुर्दिव्यं दिव्यायुधसमन्वितं रथमारुह्य वेगेन गतो नक्षत्रमण्डलं सपादयोजनमलक्ष्यं सूर्यस्योपरि संस्थितं रोहिणीं पृष्ठतः स्थाप्य राजा दशरथस्तदा रथे तु काञ्चने दिव्ये सर्वरत्नविभूषिते हंसवर्णहयैर्युक्ते महाकेतु समुच्चिते दीप्यमानो महारक्तकिरीटकटकादिभिः बभ्राज स तदाकाशे द्वितीय इव भास्करः आकर्णपूर्णचापेन संहारास्त्रं न्यजोयत संहारास्त्रं शनिर्दृष्ट्वा सुरासुरभयङ्करं कृत्तिकान्ते तदा स्थित्वा प्रविशन् किल रोहिणीं दृष्ट्वा दशरथं चाग्रेस्तस्थौ च भ्रुकुटीमुखः हसित्वा तद्भयात् सौरीरिदं वचनमब्रवीत् पौरुषं तव राजेन्द्र सुरासुरभयङ्करं देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः मायावलोकिताः सर्वे दैन्यमाशु व्रजन्ति ते तुष्टोऽहं तव राजेन्द्र तपसा पौरुषेण च वरं ब्रूहि प्रदास्यामि मनसा यदभीप्सितं दशरथ उवाच प्रसादं कुरु मे सौरे वरदो यदि मे स्थितः अद्य प्रभृति मे राष्ट्रे पीडाकार्या न कस्यचित् रोहिणीं भेदित्वा तु न गन्तव्यं त्वया शने सरितः सागराः सर्वे यावच्चन्द्रार्कमेदिनीं द्वादशाब्दं तु दुर्भिक्षं कदाचिद् भविष्यति याचितं तु मया सौरे नान्यमिच्छाम्यहं वरम् एवमस्त्विति सुप्रीतो वरं प्रादात्तु शाश्वतं कीर्तिरेषा त्वदीया च त्रैलोक्ये सम्भविष्यति प्राप्य चैनं वरं राजा कृतकृत्यो भवत्तदा एवं वरं तु साम्प्रप्य हृष्टरोमास पार्थिवः रथोपस्थे धनुः स्थाप्य भूत्वा चैव कृताञ्जलिः ध्यात्वा सरस्वती देवीं गणनाथं विनायकं राजा दशरथः स्तोत्रं सौरेरिदमथाकरोत् दशरथ उवाच नमः कृष्णाय नीलाय शिखिकण्ठनिभाय च नमो नीलमुखाब्जाय नीलोत्पलनिभाय च नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदरभयानक नमः पुरुषनेत्राय स्थूलरोणे नमो नमः नमो नित्यं शुद्धार्ताय अतृप्ताय नमो नमः नमो दीर्घाय शुष्काय कालदृष्ट्राय नैते नमः नमस्ते घोररूपाय दुर्निरीक्ष्याय ते नमः नमो घोराय रौद्राय भीषणाय करालिने नमस्ते सर्वभक्ष्याय वलीमुख नमोऽस्तु ते
सूर्यपुत्र नमस्तेस्तु भास्करो भयदायिने अधो दृष्टे नमस्तेस्तु संवर्तक नमो नमः नमो मन्दगते तुभ्यं निस्त्रिंशाय नमो नमः नमो दुःशददेहाय नित्ययोगरताय च ज्ञानदृष्टे नमस्तेस्तु कश्यपात्मजसूनवे तुष्टो ददासि त्वं राज्यं क्रुद्धो हरसि तत्क्षणात् देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः त्वयावलोकिताः सर्वे दैन्यमाशुव्रजन्ति ते ब्रह्मा शक्रो यमश्चैव ऋषयः सप्तसागराः राज्यभ्रष्टा भवन्तीह तव दृष्ट्यावलोकिताः देशाश्च नगरग्रामाः द्वीपाश्च गिरयस्तथा सरितः सागराः सर्वे नाशं यान्ति समूलतः प्रसादं कुरु मे सौरे वरदोऽसि महाबल एवमुक्तस्तदा सौरिः ग्रहराजो महाबलः अब्रवीच्च शनिर्वाक्यं हृष्टरोमास भास्करिः शनिरुवाच तुष्टोऽहं तव राजेन्द्र स्तोत्रेणानेन सुब्रत वरं ब्रूहि प्रदास्यामि मनसा यदभीप्सितं दशरथ उवाच प्रसन्नो यदि मे सौरे पीडां कुरु न कस्यचित् देवासुरमनुष्याणां पशुपन्नगपक्षिणां शनिरुवाच ग्रहणाश्च ग्रहाज्ञेयाः ग्रहाः पीडकारः स्मृताः अदेयोऽपि वरोऽस्माभिः तुष्टोऽहं तु ददामि मे देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः पशुपक्षी मृगा वृक्षाः पीडामुञ्चन्तु सर्वदा त्वया प्रोक्तमिदं स्तोत्रं यः पठेदिह मानवः एककालं क्वचित् कालं पीडामुञ्चामि तस्य वै मृत्युस्थानगतो वापि जन्मव्ययगतोऽपि वा पठते श्रद्धया युक्तः शुचि स्नात्वा समाहितः शमीपत्रैः समभ्यर्च प्रतिमां लोहजां मम मशोदनं तिलैर्मिश्रं दद्याल्लोहं तु दक्षिणां कृष्णाङ्गां महसीं वस्त्रं मामुद्दिश्य द्विजातये मद्दिने तु विशेषेण स्तोत्रेणानेन पूजयेत् पूजयित्वा जपेत स्तोत्रं भुक्त्वा चैव कृताञ्जलिः तस्य पीडां न चैवाहं करिष्यामि कदाचन गोचरे जन्मलग्ने वा दशास्वन्तर्दशासु च रक्ष्यामि सततं तस्य पीडास्वन्यग्रहस्य च अनेनैव प्रकारेण पीडामुक्तं जगद् भवेत् सूत उवाच वरद्वयं तु सम्प्राप्य राजा दशरथस्तदा मेने कृतार्थमात्मानं नमस्कृत्य शनैश्चरं शनिना चाभ्यनुज्ञातः स्वस्थानमगतं तपः स्वस्थानं च ततो गत्वा प्राप्तकामो भवत्तदा कोणः शनैश्चरो मन्दः छाया हृदयनन्दनः मार्ताण्डजस्तथा शौरिः पातङ्गिरिग्रहनायकः ब्रह्मण्यः क्रूरकर्मा च नीलवस्त्रोञ्जनद्युतिः द्वादशैतानि नामानि यः पठेच्च दिने दिने विषमस्थोऽपि भगवान् सुप्रीतस्तस्य जायते मन्दवारे शुचिः स्नात्वा मीताहारो जितेन्द्रियः तद्वर्णकुसुमैर्युक्तं सर्वाङ्गं द्विजसत्तमाः पूरयित्वान्नपानाद्यैः स्तोत्रं यः प्रयतः पठेत् पुत्रकामो लभेत् पुत्रं धनकामो लभेत् धनं राज्यकामो लभेद्राज्यं जयार्थी विजयी भवेत् आयुष्कामो लभेदायुः श्रीकामः श्रियमाप्नुयात् यद्यदिच्छति तत्सर्वं भगवान् भक्तवत्सलः चिन्तितानि च सर्वाणि ददाति च न संशयः श्रीनवग्रह पीडाहरस्तोत्रम् सिन्दूरारुणरक्ताङ्गः कर्णान्तागतलोचनः सहस्रकिरणः श्रीमान् सप्ताश्वकृतवाहनः गभस्तिमाली भगवान् शिवपूजापरायणः करोतु मे महाशान्तिं ग्रहपीडां व्यपोहतु जगदाप्यायनकरो यम्रताधारशीतलः सोमः सौम्येन भावेन ग्रहपीडां व्यपोहतु पद्मरागनिभानेन देहेना पिङ्गललोचनः अङ्गारकः शिवे भक्तो रुद्रार्चनपरायणः रुद्रसद्भावसम्पन्नो रुद्रध्यानेकमनसः ग्रहपीडाभयं सर्वं विनाशयतु मे सदा कुङ्कुमच्छविदेहेन चारुद्युतकरतः सदा शिवभक्तो बुधः श्रीमान् ग्रहपीडां व्यपोहतु धातु चामीकरच्छायः सर्वज्ञानकृतालयः बृहस्पतिः सदा कालमीशानार्चन तत्परः सोऽपि मे शान्तचित्तेन परमेण समाहितः
ग्रहपीडां विनिर्जित्य करोतु विजयं सदा हिमकुन्देन्दुतुल्याभः सुरदैत्येन्द्रपूजितः शुक्रः शिवार्चनरतो ग्रहपीडां व्यपोहतो भिन्नाञ्जनचयच्छायः सरक्तनयनद्युतिः शनैश्चरः शिवे भक्तो ग्रहपीडां व्यपोहतो नीलाञ्जननिभः श्रीमान् सैहिकेयो महाबलः शिवपूजा परो राहुग्रहपीडा व्यपोहतो धूम्राकारो ग्रहः केतुरेशान्यां दिशि स्थितः वर्तुलोतीव विस्तीर्णलोचनश्चैव विभीषणः पलाशधूम्रसङ्काशो ग्रहपीडापकारकः घोरदंष्ट्राकरालश्च करोतु विजयं मम खड्गखेटकहस्तश्च वरेण्यो वरदः शुभः शिवभक्तश्चाग्रमजनमाग्रहपीडां व्यपोहतो एते ग्रहा महात्मानो महेशार्चनभाविताः शान्तिं कुर्वन्तु मे हृष्टाः सदा कालं हितैषिणः श्रीशनिरक्षास्तोत्रम् ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तमुत्तमम् ॐ अस्य श्रीशनिस्तवराजस्य सिन्धुद्वीपऋषिः गायत्री छन्दः श्रीशनैश्चरदेवता श्रीशनैश्चरप्रीत्यर्थे पाठे विनियोगः शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखिकण्ठनिभःश्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतोरभिनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठे नित्यं सौरेर्नामार्बलैर्युतम् सुखे पुत्री चिरायुश्च स भवेन्नात्र संशयः।